श्री गणेशाय नमः। श्री गुरुवे नमः। प्रेयांसः छात्राः प्रयोगमुखस्य परिचयात्मकः प्रथमो भागः अस्माभिः दृष्टः। प्रयोगमुखे कारकपटलः, समासपटलः, तद्धितपटलः, तिङ्पटलः, कृतपटलश्चेति पञ्चपटलाः प्रकरणरूपेण विराजन्ते। तेषु आद्यतमः कारकपटलः अस्ति। प्रयोगसंग्रहे सप्तभिः कारिकाभिः कारकस्य भेदोपभेदाः आचार्यवररुचिना वर्णिताः। प्रयोगसंग्रहे सप्तभिः कारिकाभिः कारकस्य भेदोपभेदाः आचार्यवररुचिना वर्णिताः संग्रहीताः। आसां कारिकानां विवरणं विस्तृतं व्याख्यानं प्रयोगमुखे कारकपटले आचार्य धर्मकीर्तिना कृतमस्ति। प्रयोग संग्रहस्य सप्तकारिका इत्थमस्ति। प्रयोगमिच्छता ज्ञातुं ज्ञेयं कारकमादितः। संज्ञया षड्विधं भेदास्त्रयोविंशतिधा पुनः। तत्र पंचविधः कर्ता कर्म सप्तविधं भवेत्। करणं द्विविधं चैव संप्रदानं त्रिधा मतम्। अपादानं द्विधा चैव तथा धारश्चतुर्विधः। करोति कारकं सर्वं तत्स्वातन्त्र्यविवक्षया। तिङाकर्तरि अभिहिते प्रथमैव विधीयते। तृतीया चाथवा षष्ठी अस्मृता अनभिहिते द्विधा। तत्र कर्मण्यभिहिते विभक्तिं विद्धि पूर्विकाम्। अनुक्ते प्रथमां हेत्वा पंचमीं सप्तमीं तथा। तृतीया पंचमी चैव षष्ठी च करणे त्रिधा। षष्ठी चतुर्थी तृतीया संप्रदाने त्रिधा मता। पंचम्येव त्वपादाने वर्तते न तत्तोऽन्यथा। सप्तम्येवाधिकरणे कारकस्यैष संग्रहः। आसां सप्तानां कारिकाणां व्याख्यानम् एवं प्रकारेण प्रयोगमुखे अस्ति। इदानीम् एतेषां वररुचिविरचितानां श्लोकानां विवरणं प्रयोगमिच्छता इत्यादि रूपेण यो यथा विहितं प्रयोगं ज्ञातुमिच्छति तेन पुरुषेण आदितः प्रथमतः कारकं ज्ञेयं ज्ञातव्यम्। प्रयुज्यते इति प्रयोगः। अकर्तरि च कारके संज्ञायामिति घञ् प्रत्ययः। चजोपुः घृण्यतोरिति विशेषणार्थः। यकारः घञ् इति यकारः चजोपु घृण्यतो इति विशेषणार्थः। अनेनैव जकारस्य गकारः पुगंत लघुपधस्य चेति
गुणः कीदृशं कारकं संज्ञया षड्विधनाम्ना षट्प्रकारकम् इत्यर्थः। कथं तत् इत्याह कर्तृकर्म करण संप्रदापादान कर्तृकर्म करण संप्रदान अपादान अधिकरणानि चेत् अनेन रूपेण षड्विधम्। यदा पुनः तेषां स्वरूपभेदः क्रियते तदा षट्कारकानि त्रयोविंशतिधा भवन्ति। कथं केन नियमेन भवतीत्याह तत्र पंचविधः कर्ता कर्म सप्तविधं भवेत्। करणं द्विविधं चैव संप्रदानं त्रिधा मतं द्विविधमपादानं चतुर्विधमधिकरणं चेति। ज्ञेयं कारकमादितः इत्यस्य विवरणम् अत्र वर्तते। आदितः आद्यादिभ्यस्तुपसंख्यानं कर्तव्यम् इति तसिल प्रत्ययः ज्ञेयम्। अचो यत् इद्यति इति इत्वं गुणः सार्वधातुकार्धातुकयोरितिः। त्रयोविंशतिधा संख्यायाः विधार्थे धा इति धा प्रत्ययः कारकं जातिपक्षमाश्रित्य एकवचन निर्देशः कृतः। न लोकाव्ययनिष्ठा खलर्थतॄणाम् इति षष्ठी निषेधात् कारकम् इत्यत्र षष्ठी न भवति। ज्ञेयं कारकमादितः अत्र प्रसंगे इयं उक्तिः। तत्र पंचविधः कर्ता कतमः स्वतंत्रकर्ता हेतुकर्ता कर्मकर्ता अभिहितकर्ता अनभिहितकर्ता इति पंचविधः कर्ता। स्वतंत्रकर्ता इत्यस्य उदाहरणं यथा पुण्यं करोति श्राद्धः श्राद्धः पुण्यं करोति। श्रद्धा यस्यास्ति यस्मिन् वा विद्यते स श्राद्धः। प्रज्ञा श्रद्धादिभ्यो नकारो वृद्ध्यर्थः। यस्येति चेत्यकारलोपः प्रथमैकवचनं सुवृत्तविसर्गः। मैत्रीं भजन्ते सन्तः सन्तः मैत्रीं भजन्ते। श्रियमाप्नुवन्ति दक्षाः दक्षाः श्रियम् आप्नुवन्ति। विद्यामुपासते सुकृतिनः सुकृतिनः विद्याम् उपासते। स्वतन्त्रः कर्तेति कर्तृसंज्ञा तेन कर्तरि लकारो विहितः। कर्तुः अभिहितत्वात् कर्तरि प्रथमा भवति। स्वं तन्त्रं यस्य सः स्वतन्त्रः। तिङ् समानाधिकरणे प्रथमा अभिहिते प्रथमा इति वार्तिकद्वयात् प्रथमा भवति। क्रियासिद्धौ यः परापेक्षां न कुरुते स स्वतन्त्रः कर्तुच्यते। तथा चोक्तं भाष्यकारेण प्रवृत्तौ च निवृत्तौ च कारकाणां य ईश्वरः अप्रयुक्तः प्रयुक्तो वा स कर्ता नाम कारकम्। हेतुकर्ता यथा
हितं लभन्ते विनीताः विनीताः हितं लभन्ते तान् विनीतान् हितं लभमानां यः अन्यः धीरः प्रयुङ्क्ते स हितं लम्भयति विनीतान् धीरः धीरः विनीतान् हितं लम्भयति लभेश्चेति वृद्धेरपवादो नुं भवति तत्प्रयोजको हेतुश्चेति हेतुसंज्ञा हेतुमतिश्चेति णिच् चकारात् कर्तृसंज्ञा च फल साधन योग्यः पदार्थो लोके हेतुरित्युच्यते तस्य ग्रहणम् अपि नास्ति स्वतन्त्रत्वात् तस्मात् स्वतन्त्रस्य कर्तुः प्रयोजको लोके हेतुरुच्यते स्वतन्त्रस्य कर्तुः प्रयोजको लोके हेतुरुच्यते। कर्मकर्ता कर्म चासौ कर्ता चेति कर्मधारय समासः कर्म भूत्वा कर्ता भवति। किमुदाहरणं तस्वयमेव दृश्यते दुष्टजन दोषः स्वयमेव स्तूयते केदारः स्वयमेव छिद्यते प्राकृतजनस्नेहः स्वयमेव पच्यते ओदनः स्वयमेव छिद्यते वृक्षः येषाम् अयम् अर्थः। यदि कश्चित् वृक्षं छिन्नति तदा वृक्षः कर्म भवति स च वृक्षः छेदन क्रियामानुकूल्यं भजमानः स्वयमेवात्मानं छिन्नति इत्यर्थः। एतेन कर्मकर्ता भवति। कर्मवत् कर्मणा तुल्यक्रियः कर्मवत् कर्मणा तुल्यक्रियः इति कर्मवद भावः। अतिदेशोऽयं कर्मणा तुल्यक्रियः कर्ता कर्मवद भवति। कर्माश्रयानि प्रतिपद्यन्ते आत्मनेपदं यक्ष। अभिहित कर्ता चतुर्थः कर्ता इदानीम् अभिहित कर्ता यथा साधवः परार्थम् उत्पादयन्ति गां ददाति धार्मिकः ओदनं भुङ्क्ते बुभुक्षितः ग्रामं गच्छति पथिकः तमोहन्ति दिवाकरः शास्त्रमधीते छात्रः कटं करोति देवदत्तः ओदनं पचति सूपकारः शास्त्रमुपन्यसति नवीनः। तिङां कर्तरि अभिहिते प्रथमैव भवति समानाधिकरणे प्रथम अभिहिते प्रथमा इति वार्तिकद्वयात् प्रथमा भवति। अनभिहित कर्ता यथा न अभिहितम् अनभिहितम् अभिहितम् उक्तम् अनभिहितम् अनुक्तम्। अभिपूर्वक धा धातोः अक्तः अभिपूर्वक धा धातोः अर्थः कथनम् न अभिहितम् अनभिहितम् नैति समासः तस्मान्नुडचीति नुट् साधुभिः परार्थं सम्पाद्यते। साधवः परार्थम् उत्पादयन्ति इत्यस्य साधुभिः
परार्थं सम्पाद्यते देवदत्तेन ग्रामो गम्यते पच्यते ओदनः सूपकारेण अर्थिना सेव्यते राजा सुखिना क्रियते कर्म सेव्यते गंगा धार्मिकेन अनिविहिते कर्तृकरणयोस्तृतीया इति तृतीया विभक्तिर्भवति। अत्र तिङा कर्मणो अभिधानम् उक्ते कर्मणि प्रथमा अनुक्ते कर्तरि तृतीया कर्मणि तिङ द्वारा कर्मणः उक्तत्वात् एषा स्थितिर्भवति। उक्ते कर्मणि प्रथमा अनुक्ते कर्तरि तृतीया कर्मणि तिङ द्वारा कर्मणः उक्तत्वात् एषा स्थितिः भवति इति प्रयोगमुखस्य द्वितीयः पाठः सम्पूर्णः। जयतु भारतं जयतु संस्कृतम्।